बृहस्पतिः द्रवन्देन्द्रश्चाग्निश्चराष्ट्रन्दारयतां ध्रुवम् ॐ धनुर्धराय विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात्। ॐ ओषधे संबन्धे सोमेन दाराज्ञा यस्मै करोति ब्राह्मणस्य गुणराजन् वारयामसे। ॐ हिरण् डिलीट नहीं करो फिर नहीं लेना ओके ना। ॐ ध्रुवाध्यो ध्रुवा पृथिवी ध्रुवं विश्वं इदं जगतो ध्रुवाः पर्वता इमे। ॐ हिरण्यरूपसहिरण्यसन्द्रगवान्नवाच्छेतु हिरण्यवर्णः हिरण्ययात्तर्योनेर्षिद्ध्या हिरण्यदादद्यन्नमस्मै सहिरत्नानि दाशुते सुवासविधापकः तं भागं चित्रमीमहे। ओषधसंबन्धे सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगुणराजन् वारयामसे। आकृष्णेधा वर्तमानो निवेशं समर्थञ्च हिरण्येन सुधारदेन देवो याद्भुवनान् व्यपस्यन्। ॐ अग्न्यन्धोतं वृणीमहे होतारं विश्वेन आस्ये किं सुकृतम्। ॐ पर्वदेवावजाजलः इन्द्रैवेह ध्रुवस्तिष्ठ इह राष्ट्रमुधारय अभिदिष्टपृधन्यतः अधरे सन्तु शत्रवः इन्द्रैवाह वृत्रः तिष्ठ अपः क्षेत्राणि सञ्जयन् इन्द्रयेण वधेतरतो ध्रुवं ध्रुवेण हविषा तस्मै देवादिभ्रमन् अयं च ब्रह्मणस्पतिः अयं मुहूर्तस्मुहूर्तोऽस्तु। एतस्मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यंत आनुकूल्यता बलसिद्धिरस्तु। ओम तदेव लग्नं सुदिनं तदेव धाराबलं चन्द्रबलं तदेवाः विद्याबलं दैवबलं तदेव लक्ष्मीपते गृहो स्मरामि। ఏమండి ఆ కూష్మాండాన్ని కొట్టండి. कूष्मांड देवता गच्छ कूष्मांडबलं मोक्ष्वा यजमानस्याः मां रक्षा आयुकर्ता पुष्टिकर्ता दुष्टिकर्ता वृद्धिकर्ता क्षेमकर्ता ऐश्वर्यकर्ता आरोग्यकर्ता कल्याणकर्ता भवानेन कूष्मांड। महाधने धनं मेषुदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं सश्वाजापि गोरधं प्रजानां भवतमादा आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीशानां सूर्याभां श्रेयमेश्वरे। ओम हिरण्यभात्रमधो भोर्णन्ताद्भ्योसानिधि एकधां ब्रह्मणपहरति एकदविजमानाय आयुस्तेजो दधाति। मंगलनीराज देवेन्द्र शुद्धाचरण समर्पयामि नमस्करोमि नमस्कारान् समर्पयामि। माता महाराज्ञी की जय जय।
సర్వార్థ సాధకే శరణ్యే త్రయంబకే గౌరీ నారాయణి నమోస్తుతే. జరగండి సార్ ప్లీజ్ బ్యాక్ వెనక్కి పెట్టి లోపల తెలంగాణ మహాతల్లి సంపూర్ణ అనుగ్రహ సిద్ధిరస్తు తదాస్తు విజయోస్తు. ఓం యో వైతాం బ్రహ్మణో వేద అమృతేన భృతాం పురీం తస్మై బ్రహ్మ